Hari Om, Pranam, Namaskaram to all. Welcome you all in today's Mahashivratri Sadhana program, day 2, the morning session. And we are again here for this beautiful sadhana after attending the yesterday's evening Bhajan Sandhya. I hope you all enjoyed the yesterday's Bhajan Sandhya as well. Let me again draw your attention towards the guidelines which we have made for this sadhana process, this 7-day sadhana period, that we are going to follow a few guidelines. However, it is not restricted to everyone, but still we want you to follow these guidelines for your better sadhana process. Like, you need to eat pure and shuddha sattvic food, as earlier mentioned in the day 1 and the inauguration function as well. Try to eat only 2 meals a day if possible for you, and do not talk while eating. And you can eat according to your age and according to your activity. If you are doing a lot of physical activity, you can eat twice a day. But if you are working from home, if you are not going somewhere, if you are not doing very much physical activity, try to eat less. I mean, try to eat 2 times, but the quantity should be less. And as we all know that mind and body function always best on empty stomach. But if you still feel hungry, you can drink, lemon juice, seasonal fresh fruit juice. You must take warm water early in the morning so that you can detoxify yourself more and more, because in this sadhana, the detoxification is the key. You have to clean yourself from inside and outside as well. We are doing this sadhana, we are doing this virtual, puja, we are doing this, we are following this virtual practices, Vedic practices, and we are cleansing ourselves from outer self, but we need to clean ourselves from inner self as well, from internal self as well. And avoid tamasic food like smoking. If you are, avoid non-vegetarian food, consuming alcohol and fried food, etc. And one more thing which I would like to add, that ladies can also do Mahashivratri sadhana during their menstrual period. Who cannot sit on the ground, they can meditate using a pillow and chair. And one more thing, I have shared a PDF of Laghu Rudra Ashtadhyayi in the WhatsApp group. As you all know that we always chant 16 important mantras of Laghu Rudra Ashtadhyayi. In Rudra Ashtadhyayi, we have a 5th chapter, and in that chapter we chant 16 shlokas here in our sadhana led by our Panditji. So I have shared the PDF and it's available in English as well. So you can see while our Panditji chants the Laghu Rudra Ashtadhyayi mantras. So that's all what I have to say about the guidelines. And I hope you are following and doing your best. And let me welcome our Panditji Acharya Shambhu Prasad Mishra ji for the Vedic rituals, puja and then mantra japa today. मैं स्वागत करना चाहूंगा और उन्हें आमंत्रित करना चाहूंगा हमारे पंडित जी को, शंभू प्रसाद मिश्रा जी को, कि वो आए और इस पूजा को, इस पूरे कार्यक्रम को, साधना को विधिवत रूप से कराएं। Acharya Shambhu Prasad Mishra ji, go ahead sir. Shambhu ji, you are on mute, आप म्यूट पर हैं जी। धन्यवाद श्रीमान रोशन पाठक जी एवं सभी साधकों का आज द्वितीय दिवस के इस पूजन क्रम में आप सभी का हार्दिक स्वागत एवं अभिनंदन। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। श्रीगोविन्दाय वयं नुमः। प्रातः स्मरणीय गुरुवर परम पूज्य जी की श्री चरणों में प्रणाम करते हुए आज के पूजन क्रम हम यहाँ पे प्रारंभ करेंगे एवं सभी से आग्रह है कि आप जिस स्थान पर भी आप बैठे हुए हैं उस स्थान को ध्यान में रखते हुए, अपनी पवित्रता को ध्यान में रखते हुए भगवान शंकर का आज हम पूजन अर्चन करेंगे। तो सर्वप्रथम आचमन से प्रारंभ एवं पवित्रीकरण। ओम हरि ओम। ओम अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सभाय्याभ्यन्तरः शुचिः। पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु। त्रिराचम्यः। तीन बार आचमन करें। पहले हस्त प्रक्षालनम, पहले हाथ धो लीजिएगा। तीन बार आचमन करेंगे। ओम केशवाय नमः, ओम माधवाय नमः, ओम नारायणाय नमः, ओम श्री ऋषिकेशाय नमो नमः। हस्त प्रक्षालनम। हाथ धोने के उपरांत आप तिलक करेंगे स्वयं को, और आपने मॉर्निंग में शायद तिलक किया होगा, तो जिन लोगों ने नहीं किया वो तिलक कर लें। ओम हरि ओम। ओम भद्रमस्तु शिवं चास्तु महालक्ष्मी प्रसीदतु। अक्षतः सदा देवा अक्षतः पान्तु भवः। सर्वेभ्यो यजमानेभ्यो सर्वकल्याणाय एतद् तिलकं चैति दद्यात्। तदनन्तरं जी तदनंतर हम सभी पृथ्वी देवी को प्रणाम करेंगे। ओम हरि ओम। ओम पृथ्वीति मंत्रस्य मेरुपृष्ठिः सुतलं छन्दः कुर्मो देवता आसनोपवेशने विनियोगः। पृथ्वी पर छोड़ देंगे विनियोग। तदनंतर कनिष्ठिका अंगुली से जो है आप पृथ्वी को स्पर्श करें। ओम हरि ओम। ओम पृथ्वीति मंत्रस्य मेरुपृष्ठे शुक्लं छन्दः कुर्मो देवता आसनोपवेशने विनियोगः। तदनन्तरं पृथ्वी त्वयाधिता लोका देवी त्वं विष्णुनाथा त्वं च धार्य मां देवीं पवित्रं कुरु चासनम्। पृथ्वी देव्यै नमः। आधारशक्तये नमः। कुर्मासनायै नमः। सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। आपने गंध अक्षत पुष्प जो है पृथ्वी देवता को समर्पित किया। तदनंतर जो है हम स्मरण करेंगे उस परमात्मा को और 12 ज्योतिर्लिंगों का हम स्मरण करेंगे। ओम सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारं ममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशंकरम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं भस्मेशं च शिवालये। एतानि ज्योतिर्लिंगानि सायं प्रातः पठे नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति, स्मरणेन विनश्यति। ओम श्री सांब सदाशिवाय नमः। द्वादश ज्योतिर्लिंगाभ्याम नमो नमः। तो हमने सभी 12 ज्योतिर्लिंगों का जो है हमने स्मरण किया, जो कि प्रातः स्मरणीय है। और कहीं ना कहीं 12 ज्योतिर्लिंगों का बहुत महत्व है। और ज्योतिर्लिंग एक ज्योति के रूप में जो है, एक पुंज के रूप में जो है, एक आकार के रूप में, एक स्वरूप के रूप में जो है विद्यमान है। तो उन्हीं के आधार पर जो है पूरी सृष्टि का निर्माण है, पूरी सृष्टि जो है वो चलायमान है। इसी अनुरूप ये संपूर्ण सृष्टि जो है वो चलायमान है। तो कहीं ना कहीं पूजन क्रम में अधिकांश बातें इस प्रकार की भी होती हैं कि हम अनेक प्रकार के कार्यों को अपने मन से हटाकर केवल पूजन में ही अपना ध्यान जो है वो अवस्थित करें, अपने ध्यान को समर्पित करें। यह भाव हमारा जो है वह पूजन क्रम में होना चाहिए। पूजा में ही संपूर्ण, पूजन में ही संपूर्णता, सृष्टि की संपूर्णता है, क्योंकि परमपिता परमेश्वर की ही कृपा से ही हम यह पूजन करने का परम सौभाग्य हमें प्राप्त होता है। और इसी के अनुरूप हमारे जितने भी कार्य हैं, चाहे वह सकाम हो या निष्काम हो, हमारा जो पूजन क्रम चलेगा उसमें संकल्प भी आता है। तो संकल्प भी दो प्रकार का होता है, एक सकाम संकल्प, एक निष्काम संकल्प। तो सकाम संकल्प जो होता है हम अपनी कामनाओं के लिए करते हैं। जिसमें हमारी कुछ ना कुछ कामनाएं होती हैं। परंतु जो निष्काम संकल्प होता है, निष्काम संकल्प सभी कामनाओं को दूर करके, छोड़कर, त्याग कर केवल परम पिता परमेश्वर की आराधना हम उसमें करते हैं, तो यह हमारा निष्काम संकल्प है। तो इसी क्रम में जो है हम पूजन को आगे क्रमबद्धता से आगे चलाएंगे और आप सभी जो है इस प्रकार से पूजन में जुड़े हुए हैं और बहुत ही सभी बहुत सौभाग्यशाली हैं कि हम यहाँ पर आज द्वितीय दिवस का पूजन अर्चन बहुत विधि पूर्वक करने जा रहे हैं। और हमारा यह पूरा समर्पण भाव हो, क्योंकि भाव कहा गया है कि देवाधीनम जगत सर्वम मंत्राधीनम तु देवता ते मंत्रा ब्राह्मणाधीनम, अर्थात देवाधीनम जगत सर्वम, यह पूरा जगत जो है वो देवों के अधीन है, सभी 33 कोटि देवी देवताओं के अधीन है। मंत्राधीनम तो देवता, और देवता जो है वो मंत्रों के अधीन है, मंत्रों में बंधे हुए हैं। ते मंत्रा ब्राह्मणाधीनम, और जो मंत्र हैं, मंत्र संहिता है, चाहे वह ऋग्वेद हो, यजुर्वेद हो, सामवेद हो, अथर्ववेद हो, जितने भी मंत्र हैं वे सभी मंत्र ब्राह्मणों के अधीन हैं। इसीलिए जो है ब्राह्मण को साधक के रूप में श्रेष्ठ माना गया है। कहीं ना कहीं वह देवताओं से कनेक्ट करने का एक साध्य है, देवताओं से कनेक्ट होने का एक साधन है। जो भी हम मूर्ति एक आकार रूप में हम यहाँ पे स्थापित किए हुए हैं, चाहे हमने गणेश जी स्थापित किए हैं, भगवान शंकर जी का लिंग स्वरूप स्थापित किया हुआ है, तो यह एक स्वरूप है। यह हम एक भाव लेके चल रहे हैं कि हम इस प्रकार के भाव से जो है परिपूर्ण होकर हम उनके एक साकार रूप को पहले जाने, फिर उसके बाद धीरे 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 जब हमारे अंदर वो सारी प्रवृत्तियां धीरे धीरे आने लगेंगी, हम साकार से निराकार की ओर जाएंगे। क्योंकि कहा गया है कि भगवान जो है कण कण में वास करते हैं। तो इस प्रकार से हमें भगवान को ध्याना और उनका ध्यान करना, उनका भजन करना। सायंकालीन हम देख रहे थे कि बहुत अच्छे भजन अंकित जी के द्वारा भी गाए गए थे, तो मैं भी कुछ समय के लिए ज्वाइन हुआ था, तो बहुत अच्छा वहाँ पे हमें भी लगा। तो आगे का पूजन का क्रम हम प्रारंभ करते हैं, क्योंकि समय का भी अभाव रहता है। तो हम दीप प्रज्वलन करेंगे। ओम हरि ओम। ओम चंद्रमा मनसो जात चक्षुः श्रोता अजायत। ओम चंद्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायतः। ओम करकलित कपालः कुंडली दंडपाणि तरुणतिमिलनीलः व्यालयज्ञोपवीति क्रतु समय सपर्या विघ्न विच्छेद हेतु जयति वटुकनाथ सिद्धिदो साधिकानां श्री वटुक भैरवाय नमः। श्री दीपक नाथाय नमः। सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। तदनंतर जो है हम स्वस्ति वाचन का पाठ करेंगे, जो कि सभी प्रकार के कल्याण के लिए है। भद्र का अर्थ होता है कल्याण, तो स्वस्ति वाचन का पाठ हम यहाँ पे सर्वप्रथम करेंगे। स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः पृश्निमातरः शुभं जावानो विदथे कुजग्मयः अग्निर्जिह्वा वनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे स्तुष्टुवांगुंसस्तनोर्बिभ्यसे मयि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चक्रा जरसन्तनो नाम पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिकतायुर्गन्तौः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवम्। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। ॐ गणानां त्वा गणपतिग्वं हवामहे प्रियाणां त्वा प्रियपतिग्वं हवामहे निधीनां त्वा निधिपतिग्वं हवामहे वसो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्मा। ॐ अम्बे अम्बिके अम्बालिके नमानयति कश्चन स्वस्थस्य स्वकः सुभद्रिकां काम्पे लवासिनीम्। ॐ श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। शचीपुरन्दराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो सप्तसागरेभ्यो नमः। सर्वेभ्यो सप्तऋषिभ्यो नमः। रिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमो नमः। तो गणेश जी के हमने नामों का उच्चारण किया और पुनः जो है द्वादश नामों का उच्चारण हम उनके करेंगे। ओम सम्मुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशेतानि नामानि यः पठेत् शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नस्तस्य न जायते। शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। नारायणी नमोस्तुते। निर्विघ्नमस्तु। श्री गंगणपतये नमः। श्री गौर्ये नमो नमः। तो इस प्रकार से गणपति जी के पूजन के अंतर्गत उसके बाद हम जो है भगवान सूर्य को अर्घ देंगे। ओम एहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुकंपय मा भक्त्या ग्रहणार्घं दिवाकर दिवाकर मंडलाय नमः। भास्कराय नमः। भानवे नमः। पूषणे नमः। तूष्णे नमः। सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। तदनंतरम स्वस्ति संकल्पः। आज का संकल्प लेंगे। जौ तिल अक्षत द्रव्य एवं 3 बार जल के छींटे जो है आप संकल्प में रखें और इस प्रकार से हथेली पर संकल्प लें। जी रोशन जी वॉइस आ रही है ना? जी प्रभु बिल्कुल एकदम वॉइस आ रही है। आप जी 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 चलो ठीक है। तो आप सभी जो है हथेली में जिसके पास पुष्प अक्षत हो और जल हो तो आप अपने हथेली में रखें। अगर पुष्प अक्षत ना भी हो तो आप जल जो है अपनी हथेली पर रख सकते हैं। और आज का द्वितीय दिवस का संकल्प आज हम लेंगे। ओम हरि ओम। ओम विष्णु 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 नमः परमात्मने श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य अद्य श्री ब्रह्मणोनि द्वितीय प्रारार्धे श्री श्वेत वाराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलयुगे कलि प्रथम चरणे जम्बूद्वीपे भारतवर्षे भारतखंडे आर्यावृतांतर्गते दिल्ली नगर मध्ये सफदरजंग क्षेत्र स्थिते कृष्णानगर क्षेत्र स्थिते। आप भी जो है अपना अपना एड्रेस बोल दीजिएगा। कृष्णानगर क्षेत्र स्थिते षष्ठी संवत्सराणां मध्ये राक्षसनाम संवत्सरे सूर्य उत्तरायणे दक्षिण गोल मंडलांतर्गते मासानां मासोत्तमे मासे माघ फाल्गुन मासे च अद्य कृष्ण पक्षे नवम्यां शुभ पुण्यतिथौ अद्य शुक्रवासरे नुतायां च तथा च अस्मिन् समये एतद् प्रधान रूपेण यथा यथा स्थितेषु ग्रहाणां सिद्ध्यर्थं तथा च सांडिल्य गोत्रोत्पन्नोहम ब्राह्मण शंभु प्रसादोहम। अपना अपना भी जो है गोत्र और नाम ले लीजिएगा। तथा च वत्स गोत्रोत्पन्नस्य पूज्य गुरुवर्यः योगीराज महोदयस्य तथा च ऋतान्वेषी योगायन संस्थानस्य सकल कामना सिद्ध्यर्थं सर्वेषां यजमानानां सपरिवार सकुटुंब श्रुति स्मृति पुराणोक्त फल प्राप्ति हेतवे अखंड लक्ष्मी प्राप्त संरक्षणार्थम आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थम धर्म अर्थ काम मोक्ष चतुर्विध फल प्राप्त्यर्थम श्री वर्चस्वम आयुष्यम आरोग्यम आविधा क्षोभमानम महीयते धनं धान्यम पशुं बहुपुत्र लाभम सत्संवत्सरम दीर्घमायुः। अस्मिन् समये सर्वेषां यजमानानां जन्म कुंडल्यां लग्न कुंडल्यां चतुर्थांश कुंडल्यां नवमांश कुंडल्यां द्वादशांश कुंडल्यां मध्ये सर्वे ग्रहा अनुकूलाः एव भवेयुः। ग्रहाणां मध्ये सूर्य चंद्र भौम बुध बृहस्पति शुक्र शनि राहु केतु सर्वे ग्रहा यजमानानां अनुकूलाः एव भवेयुः। तथा च राश्यानां मध्ये मेघ वृक्ष मिथुन कर्क सिंह कन्या तुला वृश्चिक धनु मकर कुंभ मीन एते द्वादश राश्याः यजमानानां कृते अनुकूलाः एव भवेयुः। तथा च नक्षत्राणां मध्ये अश्विनी भरणी कृतिका रोहिणी मृगशिरा आर्द्रा पुनर्वसु पुष्य अश्लेषा मघा पूर्वा फाल्गुन उत्तरा फाल्गुन हस्त चित्रा स्वाति विशाखा अनुराधा ज्येष्ठा मूल पूर्वाखाड़ा उत्तराखाड़ा धनिष्ठा सद्विशा पूर्वा भाद्रपद उत्तरा भाद्रपद रेवती अष्टाविंशति नक्षत्राः यजमानानाम् अनुकूलाः एव भवेयुः। तथा च योगानां मध्ये सप्तविंशति योगाः यजमानानाम् अनुकूलाः एव भवेयुः। करणानां मध्ये एकादश करणानि यजमानानाम् अनुकूलाः एव भवेयुः। तथा च अस्मिन् समये एतद् सर्वप्रथमम् अस्मान् द्वारा सर्वप्रथमं गौरी गणपति पूजन पूर्वकं तथा च षोडश मातृका पूजन पूर्वकं सप्तघृत मातृका पूजन पूर्वकं नवग्रहादि पूजन पूर्वकं प्रधान देवता तथा च अस्मिन् समये ब्रह्मा विष्णु महेश पूजन पूर्वकं प्रधान देवता श्री महादेव शिव शंकर पूजन पूर्वकं एतद् संकल्पं बोलिए मम द्वारा एतद् संकल्पं द्वितीय दिवसे शुक्रवासरे मम द्वारा मम सपरिवारस्य द्वारा च इति करिष्ये करिष्यामहे। ॐ जजाग्रतो दूरमुदेति देवन्तदुसुप्तस्य तथैवैति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु संकल्प सिद्धिरस्तु। तो शिव संकल्पमस्तु, भगवान शंकर को जो है संकल्पित देव कहा गया है। तो इसीलिए जब संकल्प के बाद जो मंत्र बोला जाता है तो शिव संकल्प मस्तु, हमारा जो संकल्प हो वो भगवान शंकर जी के ध्यान के तुल्य हो या उनके ध्यान के जैसा हो, उन्हीं की तरह संकल्पवान हो। क्योंकि जब कामधेनु कामदेव जब कामदेव भी उनके ध्यान को जब भग्न करने के लिए आए तो उन्होंने जो ही काम रूपी बाण जो है भगवान शंकर पे चलाया, तो भगवान शंकर की तीसरी नेत्र जो है वो उद्घाटित हुई और कामदेव जो है वो भस्म हो गए। तो कहीं ना कहीं भगवान शंकर की इतनी आध्यात्मिक ये बीच में कट हो गया रोशन जी। जी जी हाँ, अब आवाज जी, वॉइस आ रही है? हरिओम। हाँ बिल्कुल साफ आ रही है पंडित जी। जी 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 हाँ, तो मैं बता रहा था कि जब भगवान शंकर की तीसरी नेत्र जब उद्घाटित हुई तो कामदेव को भी भस्म होना पड़ा, क्योंकि उन्होंने उनके ध्यान को, उनके संकल्प को जो है भग्न करने का प्रयास किया था। तो इसी प्रकार की बहुत सारी स्टोरीज, बहुत सारी कथाएं जो है इनमें समाहित हैं। तो हम आगे का जो है हमने संकल्प किया। संकल्प के बाद हम भगवान सर्वप्रथम सर्वगणों के अधिपति गणपति जी का हम ध्यान करेंगे। पुष्प ले लीजिए। ओम हरि ओम। ओम गणानां त्वा गणपति ग्वं हवामहे, प्रियाणां त्वा प्रियपति ग्वं हवामहे, निधीनां त्वा निधिपति ग्वं हवामहे। वसो मम आहम जानि गर्वधम्मा त्वमजासि गर्वधम्मा। ओम गजाननं भूतगणादिसेवितं कपेत्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। ओम श्री विघ्नेश्वराय नमः। तदनुसार गौरी जी का ध्यान करेंगे, माता गौरी का। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। ओम श्री नारायणी नमः। श्री गौर्यै नमः। तदनंतर ब्रह्मा विष्णु महेश जो त्रिदेवता हैं उनका ध्यान करेंगे। ओम ब्रह्मज्ञानम प्रथमं पुरस्ताद्विषीमतः सुरुचो when आवह सुभज्ञा उपमा अशविष्टाः सतश्च योनिमसतश्च विवः। ओम भूर्भुवः स्वः श्री ब्रह्मणे नमः। ओम विष्णोरराटमसि विष्णोः स्नप्त्रेष्ठो विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं विष्णवे प्रभ विष्णवे नमो नमः। तदनंतरम भगवान शंकर का ध्यान करेंगे। ओम नमः संभवाय च मयो भवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च। ओम श्री सांब सदा शिवाय नमः। तदनंतर जो हमारी कुल देवी होती हैं षोडश मातृकाएं उनका ध्यान करेंगे। ओम गौरी पद्मा सची मेधा सावित्री विजया जया देवसेना स्वधा स्वाहा मातरो लोक मातरः धृतिपुष्टि तथा तुष्टि आत्मानः कुलदेवता गणेशेनाधिकायेता वृद्धो पूजाश्च षोडश। श्री षोडश मातृकेभ्यो नमः। ओम सप्तास्यासन् परिधयस्त्रिः सप्तसमिदः कृताः देवाजदयन् तन्वानाम् अवघ्नन् पुरुषं पशुम्। षोडश मातृकेभ्यो नमः। सप्तघृतमातृकेभ्यो नमो नमः। अच्छा, उसके बाद नौ ग्रहों का ध्यान करेंगे जो कि हमारी कुंडली में विराजमान होते हैं और हमें हर प्रकार की शुभता को प्रदान करें, ऐसी हमारे मन में भाव हो। ॐ ब्रह्मा मुरारिस्त्रिपुरान्तकारे भानो शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। सूर्या सौर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलं सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रं सुखं संसनिं राहुं बाहुबलं करोतु सततं केतुः कुलस्योन्नतिः। सर्वे प्रीतिकरा भवन्तु मम ते सर्वे अनुकूलाग्रह। सर्वेभ्यो नवग्रहेभ्यो देवताभ्यो अधिदेवताभ्यो पंचलोकपालेभ्यो दश दिक्पालेभ्यो नमो नमः। तो हमने सभी ग्रहों का, उनके देवता, अधिदेवता, प्रतिदि देवता, सभी का जो है प्रार्थना की। तदनंतर परम आराध्य भगवान शिव शंकर जी का हम ध्यान करेंगे। ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमेघवरा वीतिहस्तं प्रसन्नं पद्मासेनं समन्तास्तुतममर्गणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पंचवक्त्रं त्रिनेत्रम्। ओमकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। श्री ओंकारेश्वराय नमः। श्री त्र्यंबकेश्वराय नमः। श्री सांब सदाशिवाय नमः। श्री केदारेश्वराय नमो नमः। तदनंतर जो है हमारा स्नान का क्रम होगा। सभी देवी देवताओं का हम स्नान कराएंगे, मुख्य रूप से भगवान शंकर, गौरी गणपति। ओम हरि ओम मा ओम पाद्योपाद्यम समर्पयामि, हस्त्योरर्घ्यम समर्पयामि, मुखे आचमनीयम सर्वांगे स्नानीयम चैति समर्पयामि। आपके पास शिवलिंग अगर हैं सम्मुख तो उनका आप स्नान कराएं। स्नान के बाद पंचामृत स्नान कराएंगे। ओम पंचनद्यः सरस्वतीमपि अन्ति शस्त्रोतसः सरस्वती तु पंचदासो देशे भवत्सरितः। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं, शुद्ध जल से स्नान कराएंगे। ओम शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः श्वेतः श्वेताक्षो ऋणस्ते पशुपतये कर्णाजामा अवलिप्ता नभोरूपाः पार्जन्याः। शुद्धोदक स्नानं चेति समर्पयामि। शुद्धोदक स्नानान्ते आचमनीयं जलं चेति समर्पयामि। श्री सांब सदाशिवाय नमः। आचमनीयं जलं चेति समर्पयामि। जी। तदनंतरम वस्त्रम उपवस्त्रम, भगवान गौरी गणपति भगवान शिव जी को जो है हम वस्त्र स्वरूप चढ़ाएंगे मौली। ओम युवासुवासा परिवीत आगात श्रेयान भवन्ति जायमानः तम धीरासः कवय उन्नयन्ति साध्यो मनसा देवयन्तः। वस्त्रम उपवस्त्रम चैति समर्पयामि। वस्त्रान्ते यज्ञोपवीतम, यज्ञोपवीत जो है भगवान को हम समर्पित करेंगे। ओम यज्ञोपवीतम परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। श्री गंगणपतये नमः। श्री महेश्वराय नमः। यज्ञोपवीतेनोपनयामि। यज्ञोपवीतान्ते गंधम, भगवान शंकर को एवं सभी देवी देवताओं को हम जो है चंदन समर्पित करेंगे। ओम हरि ओम ओम अगुं सुनाते अगुं पृच्छतां पुरुखा परु गंधस्ते सोमवतु मदाय रसोच्युतम्। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। श्री सांब सदाशिवाय नमः। गंधं समर्पयामि। गन्धान्ते अक्षताश्चेति समर्पयामि। अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता शोभिता मया निवेदिता भक्त्या गृहाणो परमेश्वर। गृहाणो परमेश्वर अक्षताश्चेति समर्पयामि। अक्षतानान्ते दुर्वा चढ़ाएंगे। ओम कांडात कांडात परोहंति पुरुखा पुरुखस्परि एवानो दुर्वे प्रतनु सहस्रेण शतेन च ध्रुवांकुरान समर्पयामि। तदनंतरम बिल्वपत्र। ओम नमो बिल्विने च कवचिने च वरुथिने च नमः। सुताय च सुतसेनाय च दुन्दुभ्याय च हनन्याय च नमः। श्री सांब सदाशिवाय नमः। बिल्वपत्रं समर्पयामि। तदनन्तरं पुष्पं पुष्पमालिकां माल्यादीनि सुगन्धीनि मालत्यादीनि वे प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। श्री सांब सदाशिवाय नमः। पुष्पं पुष्पमालिकां चेति समर्पयामि। ऋतुफलम् ओम या फला निर्या अफला अपुष्पाजाश्च पुष्पणि त्वामोखदे सोमो राजा विद्वान् यक्षमादमुच्यत। ऋतुफलं चेति समर्पयामि। ऋतुफलानान्ते हस्त प्रक्षालन पूर्वकम हाथ धोकर जो है नैवेद्य चढ़ाएंगे। ओम नाभ्या आसीदंतरिक्षगुं शीर्षो द्योः समवर्तत पद्भ्यां भूमि दिशः श्रोत्रान् तथा लोकान् अकल्पयन् नैवेद्यं निवेदयामि। ओम प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा। मध्ये मध्ये जलम आचमनीयं समर्पयामि। तांबूलं पुंगीफलं चेति समर्पयामि। पुंगीफलमहद्दिव्यं नागवल्लिर्दलेर्युतम् एलादिचूर्ण संयुक्तं तांबूलं प्रतिगृह्यताम्। सर्वेषां देवी देवतानां तांबूलं पुंगीफलं चेति समर्पयामि। तदनंतरम व्रत चढ़ाएंगे भगवान को। ओम यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना ते हनाकं महिमानः सन्ति जत्पूर्वे साध्याः सन्ति देवाः। भस्म चढ़ाएंगे भगवान शंकर को। ओम त्रायुखं जमदग्नेः कश्यपस्य त्रायुखम् अस्तु त्रायुखम्। ओम श्री सांब सदाशिवाय नमः। भस्मानुलेपनं समर्पयामि। ध्यानं ध्यायामि। ध्यान करेंगे। धूपम आघ्रापयामि प्रत्यक्षम दीपम चेति संदर्शयामि। दीप धूप दिखा देंगे भगवान शंकर को, सभी देवी देवताओं को। ओम विघ्नेश्वराय वरदाय सुर प्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय सुतयज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तं प्रसन्न वरदाय नमो नमस्ते। ओम श्री सांब सदाशिवाय नमः। श्री गौरी गणपतये नमो नमः। थोड़ा आरती दिखा देंगे, वैदिक आरती। ओम हरि ओम। ओम इदगुं हविः प्रजननं मे असु दशवीरगुं सर्वगणगुं स्वस्तये आत्मसनि प्रजासनि पशुसनि लोकसन्य भयसनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्त। भगवान शंकर की हमने जो है वैदिक आरती की। इसके उपरांत आज का जो हमारा क्रम है मंत्रों का उच्चारण, वह हम करेंगे। सभी जो है आप पीडीएफ खोल लें और मंत्र का उच्चारण, मुझे लगता है आप जो है सभी जो है अनम्यूट हो जाएं और सभी ने मुझे लगता है कि अपने घर पर जो है प्रैक्टिस भी की होगी शायद दिन के समय में, आपको अगर समय लगा हो तो। और आज जो है पुनः हम जो है षोडश मंत्रों का उच्चारण करेंगे, जो कि जिसे लघु रुद्री भी कहा जाता है। तो प्रारंभ करते हैं। ओम ओम। नमस्ते रुद्रमन्यव। नमस्ते नमस्ते रुद्रमन्यव। रुद्रमन्यव। उतोत इखवे नमः। उतोत इखवे उतो इखवे नमः। नमः। बाहुभ्यामुतते नमः। बाहुभ्यामुतते बाहुभ्यामुतते नमः। नमः। ॐ नमस्ते रुद्रमन्यव उत नमस्ते रुद्रमन्यव उतोत इखवे नमः। नमः। बाहुभ्यामुतते नमः। पूरे का उच्चारण करें एक बार। ॐ ॐ नमस्ते नमस्ते रुद्रमन्यव। रुद्रमन्यव उतो उतो इखवे इखवे नमः। नमः। बाहुभ्यां बाहुभ्याम उताते मुतते नमः। ठीक है, बहुत अच्छा। द्वितीय मंत्र। ओम जाते रुद्र शिवा। ओम जाते रुद्र शिवा। वॉइस नहीं आ रही है आप लोगों की। शंभू जी, मैंने ओम सभी म्यूट पे हैं। जी जी। सभी लोगों की वॉइस थोड़ा हो रही है एक साथ आने पर, तो इसलिए अच्छा, आप कोई बात म्यूट करके अपना बोलेंगे। कोई दिक्कत नहीं है, इससे मुझे पता लगेगा ना कि उच्चारण कैसा हो रहा है ना? ओके। हाँ, तो ओपन ही रखें, कोई दिक्कत नहीं है। ओम जाते रुद्र जाते शिवा। रुद्र शिवा। ॐ तनूरघोरा। जाते रुद्र तनूरघोरा। तनूरघोरा। घोरा। पाप पापकाशिनी। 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 दयानस्तन्वा। दयानस्तन्वा। संतमया। संतमया। तन्मया। गिरिसन्ताभिचाकशीः। गिरिशंता। गिरिशन्ताभिचाकशहि। बहुत अच्छे। तृतीय मंत्र। जामिखुं गिरिसन्तहस्ते। जामिखुं विवर्ख्यस्तवे। विवर्चस्तवे। शिवां गिरित्रतां। शिवां वृत्तां। कुरु माहि गुं। कुरु माहि गुं। हि पुरुखं जगत। जगत। पुरुखं जगत। जी, एक बार मैं पूरा मंत्र रिपीट कर देता हूँ। जामिखुं गिरिसन्तहस्ते विव्यर्ख्यस्तवे शिवां गिरित्रतां कुरु माहि गुं शीहि पुरुखं जगत। जगत। चतुर्थ मंत्र। ओम शिवेन वचसा त्वा। ॐ शिवेन वचसा त्वा। गिरिसाच्छा वदामसि। गिरिसाक्षात् वदामसि। यथा नः। यथा नः। सर्वमिज्जगद्यक्ष्म। सर्वमिजगदक्षम्य। सर्वमिजगद्यक्ष्म। सर्वमिजगदक्षम्य। सुमना असत। सुमना असत। असत। एक बार मैं रिपीट कर लेता हूँ। शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिजगद्यक्ष्म सुमना भव सुमना असत। जी, फिफ्थ मंत्र पर आएंगे। ओम अद्यवोच दधिवक्ता। ॐ अद्यवोच दिवक्ता। प्रथमो दैव्यो विकक। प्रथमो विवख। विखक। विकक। विखक। अहिंश्च सर्वान्। अहिंश्च सर्वान्। जम्भयञ्च सर्वान्। जम्भयं सर्वान्। सर्वांश्च जातुधान्यो। सर्वांश्च धातुधान्यो धराचिः परासुव। परासुव। बहुत अच्छे, एक बार रिपीट कर लेता हूँ। ओम अद्यवोच दधिवक्ता प्रथमो दैव्यो विकक अहिंश्च सर्वान् जम्भयञ्च सर्वांश्च जातुधान्यो धराचिः परासुव। परासुव। जी, नेक्स्ट मंत्र शिस्त्र मंत्र पर आएंगे। ओम असो जस्ताम्रो। ओम असो ताम्रो अरुण उत बभ्रुः। अरुण अरुण उपप्रभु सुमंगलः। सुमंगलः मंगलः ये चैनगुं। ये तेन रुद्रा अभितो। रुद्रा अभितो चक्षुश्रिताः। चक्षुषिताः सहस्रशो वैखागुं। सहस्रो वेखांग वैखागुं वेखांग हेड ईमहे। जी, एक बार मैं रिपीट कर लेता हूँ। असोजस्ताम्रो अरुण उत बभ्रुः सुमंगलः जयचैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेड ईमहे। इस प्रकार से बोलेंगे। नेक्स्ट सेवंथ मंत्र पर आएंगे। पंडित जी एक सवाल। जी जी, बताइए बताइए। मैं चाहूंगा चौथे वर्ष के अंदर मौ के ऊपर गुम की मात्रा थी, बट उसको बोला नहीं, हमने उच्चारण नहीं किया। कौन सा कह रहे हैं आप? मंत्र में मौ के ऊपर गुम की मात्रा को हमने गुम नहीं कहा, लेकिन बाकी सब जगह हम बोल रहे हैं। सर्वमि जगद्यक्ष्म गुण चौथे में, चौथे यस जो था शिवेन वचन गुम बोलेंगे ना वहाँ पे भी? बिल्कुल बोलेंगे। जी जी जी, बिल्कुल बोलेंगे। सर्वमि जगद्यक्ष्म गुण सुमना असत। ठीक है जी जी, अवश्य बोलेंगे वहां पर भी। जी जी, सेवन मंत्र पर आएंगे। ओम असो जो वसर्पति। ओम असो जो वसर्पति। नीलग्रीवो विलोहितः। नीलग्रीवो विलोहितः। उतैनं गोपा। उतैनं गोपा। अदृशन् अदृशन्। अदृशन् अदृशन्। नुदहार्यः। सदृष्टो मृडयाति नः। सदृष्टो मृडयाति नः। एक बार रिपीट कर लेता हूँ। ओम असो जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् अदृशन् नुदहार्यः सदृष्टो मृडयाति नः। जी, नेक्स्ट एट्थ पर आते हैं। ओम नमोस्तु नीलग्रीवाय। ओम नमो नीलग्रीवाय। सहस्राक्षाय मीडुखे। सहस्राक्षाय मीडुषे। अथो जे अस्य सत्त्वानो। अथो जे अस्य सत्त्वानो। हन्तेभ्यो करं नमः। हन्तेभ्यो करं नमः। जी, एक बार पुनः बोल लेता हूँ। ओम नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथो जे अस्य सत्त्वानो हन्तेभ्यो करं नमः। जी, नेक्स्ट नाइन्थ पर आते हैं। ॐ प्रमुञ्च धन्वनस्त। ॐ प्रमुञ्च धन्वनन्त। उभयोर्राज्ञोर्जाम। उभयोराज्ञोर्जयाम। याश्च ते हस्त इखवः। याश्च ते हस्त ईशव परा। पराता भगवो वपः। पराता भगवो वप। हाँ, वप, केवल वप। पराता भगवो वप। पराता भगवो अप। वप वप वप। वप। पराता भगवो वप। एक बार उच्चारण कर रहा हूँ। ओम प्रमुञ्च धन्वनस्त्वमुभयोर्राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप। जी, नेक्स्ट 10th मंत्र पर आएंगे। ओम विजन धनुः कपर्दिनो। ओम विजन धनुः कपर्दिनो। विशल्यो बाणवा उत। विशल्यो बाणवा उत। बहुत अच्छे। अनेशनस्य। अनेशनस्य। अनेशनस्य जा इखव। अनेशनस्य जा इखव। आभुरस्य निखंगधिः। आभुरस्य निखंगधिः। आभुरस्य निखंगधिः। आभुरस्य निखंगधिः। एक बार रिपीट कर लेता हूँ। ओम बीजं धनुः कपर्दिनो विशल्यो बाणवा उत अनेशनस्य जा इखव आभुरस्य निखंगधिः। पंडित जी, इसमें हमारे पास जो PDF है उसके अंदर वाणवा पे भी गुम लगा हुआ है। नहीं नहीं नहीं, यहाँ पे गुम नहीं है, वो लगा हुआ है। गुम नहीं आएगा। नहीं नहीं नहीं, यहाँ पे हाँ, ये स्वर थोड़ा, जी स्वर थोड़ा दीर्घ है। ठीक है, ठीक है, जाएगा। व्याकरण में 3 प्रकार के स्वर कहे गए हैं, एक उच्च, ऊच्च और ऊश्च। पहले ह्रस्व, फिर दीर्घ, फिर प्लुत। 3 प्रकार के स्वर कहे गए हैं ना व्याकरण के अनुसार। पाणिनि जी के अनुसार, महर्षि पाणिनि जी ने जो व्याकरण की रचना करी है उनके अनुसार 3 प्रकार के स्वर कहे गए हैं, जो कि उच्चारण इस प्रकार से होते हैं, ऊश्च, ऊश्च, ऊश्च। तो ये जो बाणवा उत कहते हैं हम, तो यहाँ पे जो है ऊश्च वाला लगा हुआ है, अंतिम वाला जो ऊश्च है ना जी। तो ये पाणिनि व्याकरण, तो व्याकरण का भी जो है जी। ठीक है पंडित जी, धन्यवाद जी। जी, अगला देखिए 11th मंत्र। ओम जाते। ओम जाते। हेतिर्मृदुष्टं। हेतिर्मृदुष्टं। हस्ते बभूवते धनुः। हस्ते बभूवते धनुः। तयास्मान् विश्व। तयास्मान् विश्व। तस्त्वमयक्ष्मया। तस्त्वमयक्ष्मया। मयक्ष्मया। तयास्मान् विश्व तस्त्वमयक्ष्मया। तयास्मान् विश्वतस्त्वक्षमया। परिभुज। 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 जी, एक बार मैं रिपीट कर लेता हूँ। ओम प्रमुञ्च धन्वनस्तमुभयोर। अच्छा, ये अलग मंत्र आ गया। 11वां करना है जी। जी, जातेर्हेतिर्मिडुष्टं हस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। जी, नेक्स्ट है 12th मंत्र। ओम परिते धन्वनो। ओम परिते धन्वनो। हेतिरस्मान् हेतिरस्मान् वृणक्तु विश्वतः वृणक्तु विश्वतः अथोज इकुदिस्त अथो ज इकुदिस्त वारे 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 अस्मिन्निदेहि तम्म। अस्मिन्निदेहि तम्। जी रिपीट कर रहा हूँ। ओम परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथोज इकुदिस्तवारे अस्मिन्निदेहि तम्म। जी नेक्स्ट 13 पर आएंगे। ओम अवतत्य धनुष्टगुं। ओम अवतत्य धनुष्टगुं सहस्राक्ष सते खुधे सहस्राक्ष शते सते निशीर्ज शल्यानां निशीज शल्यानां मुखा शिवो नः मुखा शिवो न सुमना भव सुमना भव सुमना भव। एक बार रिपीट कर रहा हूँ। ओम अवत्य धनुष्टगुं सहस्राक्ष शते कुदे निशीर्ज शल्यानां मुखा शिवो नः सुमना भव। जी नेक्स्ट है 14 मंत्र। ओम नमस्त आयुधाया। ओम नमस्त आयुधाः नातताय धृष्णवे नातताय धृष्णवे उभाभ्यां मुतते नमो उभाभ्यां मुतते नमो नमो बाहुभ्यां तव धन्वने बाहुभ्यां तन्वने। जी दोबारा रिपीट कर रहा हूँ। ओम नमस्त आयुधाया नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। जी नेक्स्ट 15 मंत्र पर आएंगे। ओम मानो महांतमुतमानो। ओम मानो महांतमुतमानो अर्भकम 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 मान उक्षन्तमान मान उक्षन्तमान उक्षितम उक्षितम जी मानो वदिः मानो वदिः पितरं मोतमातरं पितरं मोतमातरं मानः मानः प्रियास्तन्वो रुद्ररीरिखः प्रियास्तन्वो रुद्ररीरिखः प्रियास्तन्वो रुद्ररीरिखः प्रियास्तन्वो रुद्ररीरिखः। जी जी देखिए दोबारा रिपीट कर रहा हूँ। ओम मानो महांतमुतमानो अर्भकं मान उच्छन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। जी नेक्स्ट मंत्र अंतिम षोडश मंत्र। ओम मानस्तोके तनये। ओम मानस्तोके तनये मान आयुखी मान आयुखे मानो गोकुमानो मानो गोकुमार अश्वे खुरीरिखः अश्वे खुरीरिखः। जी मानो वीरानुद्रभामिनो मानो वीरानुद्रभामिनो मानो वीरानुद्रभामिनो मानो वीरानुद्रभामिनो वधिर्हविकमन्तः विक्मन्तः। वधिर्हविक्मन्तः। वधिर्हविक्मन्तः। जी। सदमित्वा हवामहे। सदमित्वा हवामहे। जी। तो ये षोडश एक बार दोबारा उच्चारण कर रहा हूँ। ओम मानस्तोके तनये मान आयुखे मानो गोकुमानो अश्वे खुरीरिकः मानो वीरानुद्रभामिनो वधिर्हविक्मन्तः सदमित्वा हवामहे। इस प्रकार से मंत्र का पूर्ण उच्चारण हुआ और सभी का उच्चारण धीरे धीरे बहुत अच्छा आप जो है गति पकड़ रहे हैं और कहीं ना कहीं आप जो है इसको बहुत अच्छे से आप उच्चारण करेंगे, क्योंकि अभी हमारे पास 4 डेज और बचे हुए हैं, तो कहीं ना कहीं हम और अच्छे से बहुत ही अच्छे तरीके से शुद्धता से इन मंत्रों का उच्चारण कर पाएंगे। और आज का जो अगला जो महामृत्युंजय जप का यहाँ पर प्रतिदिन की भांति आज भी जो है हम महामृत्युंजय जप करेंगे, 108 जप। तो सभी अपनी माला को जो है वो हथेली में रखें और माला को किस प्रकार से पकड़ें पहले आज आपको ये भी सीखना बहुत आवश्यक है, क्योंकि सबसे पहले जो है ये जो ये भाग होता है जहाँ पे माला हमारी समाप्त होती है और जहाँ से प्रारंभ होती है, तो यहाँ पे थोड़ा सा इस माला को आप जो है जल से थोड़ा भिगो लें। जल से भिगोने के बाद आप दोनों नेत्रों पर स्पर्श करें इस प्रकार से, और जल से संपूर्ण माला को शुद्ध करें। शुद्धता का होना बहुत आवश्यक है। संपूर्ण माला को जल से शुद्ध कर लें, इस प्रकार से शुद्ध कर लें, और उसके बाद आपके पास अगर गौमुखी है तो गौमुखी रखें, गौमुखी को धारण करें और गौमुखी धारण करने के बाद इसमें माला प्रविष्ट करें, माला का प्रवेश कराएं इस प्रकार से। अब आपने झोली में जो है माला रखी हुई है, परंतु इसको जपने का जो विधान है ये थोड़ा सा जान लें कि इस प्रकार से आप रखेंगे। ये तो जो हमारी अनामिका और अंगुष्ठ जो हमारी फिंगर है, इन फिंगर को माला के बीच में रखें इस प्रकार से, माला को जो है बीच में रखें इस प्रकार से। दिखाई दे रहा है सबको? जी। तो इसके बाद जो है ये जो मध्यमा अंगुली है हमारी, मध्यमा अंगुली से आप जो है माला को धीरे धीरे, जब आपका जप होते रहता है, आपके जप जब एक के बाद एक दूसरा जप आपका होता है, तो आप जो है धीरे धीरे इसको जो है इस प्रकार से ये आप पीछे को करते रहेंगे, जिससे कि आपको पता चले कि माला की गिनती भी हो रही है, आपको इंगित भी हो जाएगा कि किस प्रकार से आप जो है माला कर रहे हैं। और ये दो कनिष्ठिका और तर्जनी जो फिंगर है, ये हमारी बिल्कुल माला से और ये जो जप इससे भी दूर रहेगी। ठीक है, कैसे किस प्रकार से, अंदर कनिष्ठिका दूर है और इस प्रकार से ये फिंगर जो है आप जो है इस प्रकार से बाहर आप इसको निकालेंगे और इस प्रकार से आप जो है जप करने के लिए बैठेंगे। और जप के दौरान ये बात का विशेष ध्यान रखें कि किसी प्रकार का व्यवधान ना हो। पंडित जी, जी अगर ये झोला नहीं है तो माला को ऐसे रखने का मतलब कुछ है कि पैरों पे रख लें, घुटने पे नहीं या नहीं नहीं, कैसे? पैरों पे नहीं रख सकते, पैर पे उसको टच नहीं कर सकते रुद्राक्ष की माला को। हाँ हाँ। ये है कि आप जो है आपके पास कोई कपड़ा हो, कपड़े से उसको ऐसे आच्छादित कर लें, या इस प्रकार से भी जप सकते हैं आप, खुली माला भी जप सकते हैं, कोई दिक्कत नहीं है, पर वो ऊपर हो, मतलब आपके पैरों पर टच ना हो, है ना। इस प्रकार से जैसे माता जी जप रही हैं, जैसे याग्निक जी जप रही है माला को, इस प्रकार से बहुत अच्छे तरीके से उनका तरीका ठीक है। अगर आपके पास ये झोली नहीं है तो आप इस तरीके से माला को जप सकते हैं, ठीक है। ठीक जी, शुक्रिया। जी सभी से एक अनुरोध ये भी रहेगा कि आप सभी अपनी वीडियो को स्टार्ट कर लें ताकि हम आपको देख सकें जिस समय आप चैंट कर रहे हैं। आप सभी से एक रिक्वेस्ट है, you all are requested to start your videos while chanting Mahamrityunjaya mantra. Thank you everyone. Go ahead Shambhu ji. जी, अब प्रारंभ करेंगे। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ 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 त्र्यम्बकं यजामहे सुगन्धिं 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 पुष्टिवर्धनम् उर्वारुक्म्यो वन्दनान् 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 मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्म्यो वन्दनात् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुक्म्यो वन्दनान् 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 मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सुशान्तिर्भवतु। धीरे धीरे अपने नेत्रों को खोलें और भगवान शंकर का ध्यान करते हुए दोनों नेत्रों को उद्घाटित करें। तो आज का जो यह द्वितीय दिवस का जो पूजन क्रम आज का हुआ और पुनः सायंकालीन सत्र में सभी लोग जो है अपनी उपस्थिति दर्ज कराएंगे एवं कल तृतीय दिवस के पूजन में हम सभी पुनः दोबारा सभी से भेंट होगी। अभी के लिए बहुत बहुत धन्यवाद। Thank you so much, Acharya Shambhuji, for today's rituals, puja and Mahamrityunjaya mantra jap. And today we are also having evening Sandhya Bhajan program at 7 p.m. in the evening. So I welcome you all in today's Bhajan Sandhya. So today we will start with the Bhajan Sandhya and then meditation in the evening, Raj Yoga meditation. So आप सभी शाम के संध्या भजन में जरूर उपस्थित हो। दिन भर हम जब किसी न किसी कार्यों में व्यस्त होते हैं और संध्या को भजन संध्या में जब हम पहुंचते हैं तो कहीं ना कहीं एक रिलैक्सेशन हमें मिलता है। और कल की भजन संध्या में अगर आप उपस्थित होंगे तो आपको इसका अनुभव भी प्राप्त हुआ होगा। तो ठीक उसी प्रकार आज भी भजन संध्या का प्रोग्राम है इवनिंग में और आप सभी का स्वागत रहे। तब तक के लिए आप सभी से यहीं से आज्ञा चाहेंगे। हृदय से धन्यवाद। फिर से मिलते हैं संध्या भजन में। Thank you everyone. Roshan ji, एक बात जी जी कह सकते हैं, ये पंडित जी ने इतना सुंदर व्याख्यान करते हैं और जो षोडश मंत्र हैं उनका जो हम लोग पढ़ते हैं उसके मायने भी किसी एक दिन थोड़ा सा टाइम निकाल के अगर वो समझा सकें। जी लिखा हुआ तो है, लेकिन वो संडे आ रहा है, ये जो संडे आ रहा है हमारा, तो उस दिन विशेष रूप से गुरुजी का लेक्चर इन्हीं चीजों पर होना है कि ये जो व्याख्यान, ये जो हम चीजें कर रहे हैं, तो वो भी आपकी जो अभिलाषा है, जिज्ञासा है, उसके ऊपर प्रकाश संडे को डाला भी जाएगा। तो अभी हम अभ्यास कर रहे हैं और उसके मर्म को हम रविवार के दिन, जो रविवार का हमारा सेशन होगा मॉर्निंग का, उसमें पंडित जी हमें ठीक इसी प्रकार से जो हम क्रमबद्ध कर रहे हैं, करने के बाद या उससे पहले गुरु जी का एक व्याख्यान इन्हीं विषयों पर रहेगा। तो आपको जो जिज्ञासा है वो उस समय उसको हम स्थान दे पाएंगे। ठीक है, धन्यवाद, thank you.